दुर्गे स्मृता हरसिभेतमशेषजन्तोस्वस्थे स्मृता मतिमतेव शुभां ददासि दारिद्र्यदुःखभयहारिकान्तदन्या सर्वोपकारकरणाय सात्वचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवि नारायणि नमोऽस्तु ते शरणागतदीनार्थपरित्राणपरायणे सर्वस्यापि हरे देवि नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्त्राहि नो देवि दुर्गे देवि नमोऽस्तु ते रोगानशेषानपहंसि तुष्टाष्टापकामान् सकलानभीष्टान् त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताश्रयतां प्रयान्ति सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरि एवमेव त्वया कार्यमस्मद्वैरि विनाशनम् श्री महाकाले महालक्ष्मी महासरस्वती स्वरूपिण्यै श्री पूर्णकला राजराजेश्वरी देव्यै नमो नमः दिव्य नीराजनम् सन्दर्शयामि सुवर्ण दिव्य मंत्र पुष्पम् समर्पयामि छन्दोभिरखिलैः स्तुत्यैश्चन दृतैश्च गन्धरे छत्रम् स्वीकुरु सुवर्णम् राजराजेश्वरीष्टदे व्योमकेशि विशालाक्षि वयोऽवस्था विवर्जिते व्यजनेन वरिष्ठेन बीजयामि विशारदे ध्वजस्त्रतटाटके ध्वजनिगणसेवते ध्वजन्ते दृशयाम् नित्य राजराजेश्वरीष्टदे बाणतोणीन सन्धात्रि बाणचित्करपूजिते बाणन्ते दृशयाम् यद्य भाग्यदे वरवर्णे दुर्लभे दुर्गमे दुर्गे दुर्गकष्ट निवारणे दर्पणम् दर्शयाम् यद्य दुराचार विघाते कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो वृद्धिः प्रचोदयात् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् गौरीमिमायसनिलानि चक्षत्येकपदे द्विपदी सारदुष्पदी अशरामये नमवे गोवृषे सहस्राक्षरपरमेभ्यो ॐ सोमो वा एतस्य राज्यमादत्ते यो राजा सम्राज्यो वा सोमेन यजते एव सुवामेतानि हवीपुंसि भवन्ति एतावन्तो वै देवानागुं सवाः एवास्मै सवान् प्रयच्छन्ति त एनम् पुनः सुवन्दे राज्याय देवसो राजा भवति यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिरस्य परस्महेश्वरः